मम स्क्रीन् दृश्यते वा व्याकरणपरिचयः दशगणः इति लिखितमस्ति तत् दृश्यते आम् दृश्यते एव अस्तु प्रारम्भं कुर्मः वा आम् अस्तु तर्हि नमस्सर्वेभ्यः मम नाम नीलेशः अहमपि संस्कृतस्य कश्चन छात्रः अस्मि अद्य अस्मिन् वर्गे वयं व्याकरणस्य किञ्चित् परिचयं स्वीकुर्मः दशगणानां विषये अधिकं जानीमः वर्गस्य प्रारम्भे किञ्चित् वन्दनं कृत्वा अनन्तरम् अग्रे गच्छामः प्रायः व्याकरणस्य वर्गे एतादृशं वन्दनं क्रियते येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् अस्तु तर्हि वर्गस्य प्रारम्भं कुर्मः वर्गे यत्र कुत्रापि संशयः अस्ति तर्हि अवश्यं वदतु यदि अहं शीघ्रं शीघ्रं वदन् अस्मि किञ्चित् शनैः शनैः मया वक्तव्यमस्ति चेत् अपि अवश्यं वदतु कुत्रापि चिन्ता मास्तु यत्र कुत्रापि प्रश्नः अस्ति किमपि स्पष्टं नास्ति तत् सर्वं पुनरेकवारम् अहं वक्तुं शक्नोमि केवलं तत्र वदतु एतत् स्पष्टं नास्ति पुनः वदतु इति कृपया वदतु तत्पश्चात् अहं तत् पुनरेकवारं वदिष्यामि अस्तु तर्हि प्रारम्भं कुर्मः दशगणानाम् अध्ययनं कुर्मः परन्तु तस्मात् पूर्वं कांचित् पीठिकां पश्यामः वयं सर्वे जानीमः संस्कृतभाषायां वाक्यानि कथं निर्मितानि सन्ति इति पृच्छामश्चेत् संस्कृतभाषायां वाक्यानि पदानां समूहेन निर्मितानि सन्ति अतः वाक्यम् इत्युक्ते पदानां समूहः इति वक्तुं शक्यते रामः वनं गच्छति अस्मिन् वाक्ये रामः एतदपि पदमस्ति वनम् एतद् अन्यत् पदमस्ति गच्छति इति अपरं पदमस्ति पदानां संस्कृतभाषायां मूलरूपेण विभागद्वयं कृतमस्ति सुबन्तपदानि तथा तिङन्तपदानि सुबन्तपदानि इत्युक्ते नामपदानि तिङन्तपदानि इत्युक्ते क्रियापदानि अतः रामः वनं गच्छति अस्मिन् वाक्ये रामः इति सुबन्तपदमस्ति वनम् इत्यपि सुबन्तपदमस्ति गच्छति इति तिङन्तम् इत्युक्ते क्रियापदम् अस्ति अतः सर्वदा स्मर्तव्यं वाक्ये प्रत्येकः शब्दः सुबन्तपदमस्ति नो चेत् तिङन्तपदमस्ति यः शब्दः सुबन्तपदमपि नास्ति तिङन्तपदमपि नास्ति एतादृशः शब्दः वाक्ये भवितुमेव न शक्यते वाक्यस्य प्रत्येकः शब्दः सुबन्तपदं तु भवति नो चेत् तिङन्तपदं भवति सुबन्तपदम् इत्युक्ते किं तत् पश्यामः सुप् प्लस् अन्तम् इस् इक्वल् टु सुबन्तम् तिङ् प्लस् अन्तम् इस् इक्वल् टु तिङन्तम् कः अर्थः सुप् इति कश्चन प्रत्ययस्य नाम अस्ति यस्य अन्ते सुप् प्रत्ययः आगच्छति सः सुबन्तम् यस्य अन्ते तिङ् प्रत्ययः आगच्छति सः तिङन्तम् सुप् प्रत्ययः इत्युक्ते किम् ये प्रत्ययः प्रातिपदिकेभ्यः आगच्छन्ति ते सुप् प्रत्ययः प्रातिपदिकम् इत्युक्ते नामपदस्य मूलरूपम् उदाहरणं पश्यामः चेत् प्रायः स्पष्टं भवेत् राम इति प्रातिपदिकमस्ति तत्र औ इति प्रथमाद्विवचनस्य प्रत्ययः आगच्छति चेत् राम प्लस् औ इस् इक्वल् टु रामौ इति प्रथमाद्विवचनस्य रूपं भवति अतः प्रातिपदिकं प्लस् सुप्रत्ययः इस् इक्वल् टु नामपदम् इति समीकरणं वयं वक्तुं शक्नुमः
उदाहरणं किं राम इति प्रातिपदिकं प्लस औ इति कश्चन सुप् प्रत्ययः रामौ इति नामपदम् सर्वाणि विभक्तिरूपाणि इत्युक्ते रामः रामौ रामाः रामं रामौ रामान् एतानि सर्वाणि विभक्तिरूपाणि अनेन प्रकारेण एव निर्मितानि सन्ति किञ्चन प्रातिपदिकमस्ति कश्चन सुप्रत्ययः अस्ति तयोः मेलनेन नामपदस्य निर्माणं भवति एतादृशं सुबन्तपदस्य निर्माणं भवति तिङन्तपदानां विषये किं वक्तुं शक्यते ये प्रत्ययः धातुभ्यः आगच्छन्ति ते तिङ्प्रत्ययः अतः तिङन्तशब्दानां विषये अपि तादृशं समीकरणं लेखितुं शक्यते धातु प्लस् तिङ्प्रत्ययः इस् इक्वल् टु क्रियापदम् पश्यतु प्रातिपदिकं प्लस् सुप्रत्ययः इस् इक्वल् टु नामपदम् धातु प्लस् तिङ्प्रत्ययः इस् इक्वल् टु क्रियापदम् यथा अस् वयं सर्वे जानीमः धातुः अस्ति ति इति तिङ्प्रत्ययः अस्ति ति तहान्ति एते सर्वे तिङ्प्रत्ययः सन्ति अस् प्लस् ति इस् इक्वल् टु अस्ति इति तिङन्तपदस्य निर्माणं भवति अस्मिन् वर्गे वयं धातुगणानां विषये अधिकं पश्यामः अतः सुप् प्रत्ययानां विषये अत्र चर्चा न भविष्यति अग्रे गत्वा अस्मिन् वर्गे वयं तिङ्प्रत्ययानां विषये विस्तारेण चर्चां कुर्मः अतः किं समीकरणं वयं स्वीकृत्य अग्रे गच्छामः धातु प्लस् तिङ्प्रत्ययः इस् इक्वल् टु क्रियापदम् एतत् समीकरणं स्वीकृत्य वयम् अग्रे गच्छामः एतावत् यावत् संशयः सन्ति चेत् कृपया पृच्छन्तु नो चेत् अग्रे गच्छामः हौ टु अरैव् दिस् सूप् क्षम्यतां किं पृष्टवान् उच्चैः वदतु कृपया हौ टु अरैव् दि सूप् अन्ते हौ टु अरैव् दि सूप् सूप् अन्ते किं सूप् इत्युक्ते किं सूप् इत्युक्ते प्रत्ययानां समूहः येषां प्रत्ययानां योजनेन रामः रामौ रामः इति सर्वाणि रूपाणि भवन्ति ते सर्वे प्रत्ययाः मिलित्वा सुप् इति नामं स्वीकुर्वन्ति इति नाम स्वीकुर्वन्ति दट् इस् ओके बट् वाट् इस् सू अण्ड् वाट् इस् इप् हौ दे आर् यथा भवतः नाम शङ्कर अस्ति वाट् इस् श वाट् इस् क वाट् इस् र अस्य उत्तरं दातुं शक्यते वा न शक्यते सुप् इति नाम अस्ति प्रत्ययानां समूहस्य सो हौ इस् इट् डिरैव्ड् इट् इस् अ लिस्ट् आफ् प्रत्ययास् इट् इस् अ शार्ट् फार्म् फार् देट् लिस्ट् वयं किं कुर्मः सा आवली अस्ति सो देर् इस् नो लाङ्ग् फार्म् सी देर् इस् दिस् लिस्ट् यु जस्ट् शार्टन् द लिस्ट् बै वन् नेम् विच् इस् काल्ड् सुप् You got it? That is, I understand. One second. That is, I understand. Starting from Prathama Purushaha Parasmai Padi. No. You are confusing. First please. Letter to Atmane Padi, last letter. No. You are confusing. You are confusing between Ting and Sup. Sup is basically only for Namapadas. Namapada. Okay. Right. Correct. Okay. Ting is for Kriyapadas. Right? So just like the way you said starting from something, so you start from Prathama Vibhakti Ekvachan and you go all the way till Saptami Bahuvachan. So the starting letter of Prathama Ekvachan Su and the ending letter of Saptami Bahuvachan, you combine them to form Sup. Okay. Got it? Aneneva Prakarena, Ting Pratyayaha Katham Santi. Please repeat it once more. So there are 21 pratyayas, right? You have 7 vibhaktis and you have 3 vachans. 7 into 3 is equal to 21. Okay. You put these all 21 pratyayas in one line. The short for creating a short form, you pick up the first letter of the first pratyaya and the last letter of the last pratyaya and you just combine them and you call that as a short form for that entire sequence. Okay. Here? महोदय अत्र चाट् मध्ये अपि पश्यतु वदतु भगिनी वदतु चाट् मध्ये अपि पश्यतु तत्र तिङन्त प्रत्ययाः सन्ति तत् स्वीकृत्य वदतु
चार्ट चैट मध्ये हाँ भवान चैट मध्ये पश्यति चेत् भगिनी तिङ् प्रत्ययानां तथैव आवली लिखितवती तिप् तस् जीति सर्वं भगिनी लिखितवती तत्रापि तिङ् अस्य शब्दस्य निर्माणं कथं भवति तिप् इति प्रथमः प्रत्ययः तस्य प्रथमं वर्णं ति अनन्तरं तिप् तस् जी सिप् थस् थ मिप् वस् मस् त आतां च था सा थां द्वम् इट् वहि महिङ् अन्तिमप्रत्ययः महिङ् तस्य अन्तिमवर्णङ् एतयोः मेलनेन तिङ् इति रूपस्य निर्मा इति नामपदस्य निर्माणं भवति इति नाम्नः निर्माणं भवति ज्ञातवान् सो सुप् एण्ड् तिङ् आर् इफेक्टिव्लि शार्ट् फार्म्स् फार् अ ग्रूप् आफ् प्रत्ययास् अग्रे गच्छामः अस्तु तर्हि धातु प्लस् तिङ् प्रत्ययः इत् इस् इक्वल् टु क्रियापदम् इति वयं दृष्टवन्तः धातूनां विषये किञ्चित् अग्रे पश्यामः वयं सर्वे जानीमः धातु इत्युक्ते क्रियापदस्य मूलरूपं यथा खाद् पठ लभ वन्द् एते सर्वे धातवः सन्ति संस्कृतभाषायां प्रायः 2000 धातवः 2000 प्रायः 2000 धातवः सन्ति एतेषां धातूनां विभागद्वयं कृतम् अस्ति परस्मैपदिनः धातवः इत्युक्ते पठति खादति गच्छति एते सर्वे नो चेत् आत्मनेपदिनः धातुनः यथा लभते वन्दते डयते एते सर्वे आत्मनेपदिनः धातवः केचन धातवः उभयोः पदयोः प्रयुज्यन्ते ते उभयपदिनः धातवः इत्युक्ते क्रू धातुं स्वीकुर्मः चेत् क्रू धातोः परस्मैपदस्य अपि रूपाणि भवन्ति करोति कुरुतः कुर्वन्ति आत्मनेपदस्य अपि रूपाणि भवन्ति कुरुते कुर्वाते कुर्वते अतः क्रू धातु उभयपदि धातु अस्ति पच धातुं स्वीकुर्मश्चेत् पचति पचतः पचन्ति नो चेत् पचते पचेते पचन्ते अतः पच धातु अपि उभयपदी धातु अस्ति अनेन प्रकारेण धातूनां त्रयः विभागाः कृताः परस्मैपदिनः धातवः आत्मनेपदिनः धातवः उभयपदिनः धातवः एतत्तु अभवत् धातूनां विषये तिङ् प्रत्ययानां विषये अपि पश्यामः तिङ् प्रत्ययाः कति सन्ति प्रत्येकस्य लकारस्य 18 तिङ् प्रत्ययाः सन्ति लट् लकारं स्वीकुर्मः चेत् तस्य 18 सन्ति लृट् लकारं स्वीकुर्मश्चेत् तस्य 18 सन्ति एते प्रत्येकस्य लकारस्य 18 18 किमर्थम् त्रयः पुरुषाः प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः त्रीणि वचनानि एकवचनं द्विवचनं बहुवचनं 3×3 9 परस्मैपदस्य 9 आत्मनेपदस्य यथा तीतः अन्ती सीतः थ मी वहमः एते परस्मैपदस्य प्रत्ययाः ते इते अन्ते से इथे द्वे एव हे महे एते सर्वे आत्मनेपदस्य प्रत्ययाः इतोपि एतावत्पर्यन्तं संशयाः सन्ति चेत् पृच्छन्तु नो चेत् अग्रे गच्छामः अस्तु तर्हि वयं किं दृष्टवन्तः धातु प्लस् तिङ् प्रत्ययः इस् इक्वल् टु क्रियापदम् परन्तु तत्र एकः विशेषः आगच्छति सर्वेषां धातूनां रूपाणि समानानि न भवन्ति उदाहरणं पश्यामः चेत् पठ धातोः भवति पठति परन्तु क्री धातोः क्रीति इति न भवति क्रीणाति कुतस्मात् णा इति आगच्छति अनन्तरम् अस धातोः भवति अस्ति दा धातोः भवति ददाति नृत् धातोः यकारः आगच्छति नृत्यति आप धातोः नो आगच्छति आप्नोति अतः प्रश्नः आगच्छति एकं नूतनं धातुम् अहं ददामि चेत् तस्य धातोः रूपाणि कथं भवन्ति इति कीदृश इति कथम् अहं जानीयम् इत्युक्ते एकं धातुं ददामि चेत् दा धातुवत् तस्य रूपाणि भवन्ति नो चेत् आप धातुवत् भवन्ति नो चेत् क्री धातुवत् भवन्ति एतद् अहं कथं जानामि इति प्रश्नः आगच्छति तस्य उत्तरं ज्ञातुं गणविकरणानां ज्ञानम् आवश्यकमस्ति अतः वयं पूर्वं किं दृष्टवन्तः धातु प्लस् तिङ् प्रत्ययः
इज इक्वल टू क्रियापदम परंतु सम्यक रूपेण पश्यामः चेत् तत्र अन्यः अपि एकः प्रत्ययः आगच्छति धातु प्लस विकरण प्रत्ययः प्लस तिङ् प्रत्ययः इज इक्वल टू क्रियापदम् एषः विकरण प्रत्ययः अस्ति तेन कारणेन भिन्नानां धातूनां रूपाणि भिद्यन्ते अतः भिन्नानां धातूनां विकरण प्रत्ययः भिद्यन्ते अतः रूपाणि भिद्यन्ते येषां विकरण प्रत्ययाः समानाः सन्ति तेषां रूपाणि अपि समानानि भवन्ति अतः गणविकरणां दशगणानाम् अध्ययने अस्य विकरण प्रत्ययस्य ज्ञानं बहु आवश्यकमस्ति भिन्नाः विकरण प्रत्ययाः भिन्नानि रूपाणि कारयन्ति अतः विकरण प्रत्ययानां विषये किञ्चित् अधिकं पश्यामः संस्कृतभाषायां दश विकरण प्रत्ययाः सन्ति अतः धातूनाम् अपि दश गणाः कृताः सन्ति प्रत्येकस्य गणस्य एकः विकरणप्रत्ययः अस्ति अतः प्रत्येकस्य गणस्य सर्वेषां धातूनां रूपाणि प्रायः समानानि भवन्ति अतः एकवारं विकरणप्रत्ययं जानामि चेत् तस्य गणस्य सर्वेषां धातूनां रूपाणां सिद्धिः प्रायः ज्ञायते एव किमर्थं समाना भवति अतः ज्ञायते एते दशगणाः जनैः प्रायः प्रथमगणः द्वितीयगणः तृतीयगणः अप् टु दशमगणः अनेन रूपेण एव ज्ञायन्ते परन्तु प्रत्येकस्य गणस्य विशेषनाम अपि अस्ति कीदृशम् एतद् नाम दत्तमस्ति प्रत्येकस्य गणस्य नाम तस्य गणस्य प्रथमं धातुम् अनुसृत्य निर्मितम् अस्ति उदाहरणं पश्यामः चेत् प्रथमगणस्य प्रथमः धातुः भू अतः प्रथमगणस्य नाम अस्ति भ्वादिगणः अष्टमगणस्य प्रथमः धातुः अस्ति तन् अतः अष्टमगणस्य नाम अस्ति तनादिगणः आदयः सर्वेषां गणानां नामानि तेषां प्रथमधातुम् अनुसृत्य निर्मितानि सन्ति धातुपाठः समीपे अस्ति चेत् अनन्तरम् उद्घाट्य पश्यन्तु प्रत्येकस्य गणस्य नाम किम् अस्ति अनन्तरं पश्यामः पीपीटी मध्ये अपि प्रत्येकस्मिन् गणे के के धातवः सन्ति तत् अनन्तरं धातुपाठम् उद्घाट्य पश्यन्तु अतः अस्मिन् वर्गे वयं किं कुर्मः प्रत्येकस्य गणस्य विस्तारेण अध्ययनं कुर्मः परन्तु एतेषां गणानां वयं प्रथम द्वितीय तृतीय अनेन क्रमेण अध्ययनं न कुर्मः किमर्थं न कुर्मः केचन गणाः बहु महत्त्वपूर्णाः सन्ति केचन गणाः तादृशमहत्त्वपूर्णाः न सन्ति अतः ये गणाः महत्त्वपूर्णाः सन्ति तेषां प्रथमम् अध्ययनं कुर्मः अनन्तरम् अन्येषां धातूनाम् अन्येषां गणानाम् अध्ययनं कुर्मः एतावद्यावत् संशयः सन्ति वा अग्रे गच्छामः अस्तु अग्रे गच्छामः तर्हि इदानीं प्रथमगणस्य अध्ययनं कुर्मः प्रथमगणस्य नाम अस्ति भ्वादिगणः प्रथमगणस्य विकरणप्रत्ययः अस्ति अ अ इति प्रथमगणस्य विकरणप्रत्ययः अस्ति किम् उदाहरणं धातु प्लस विकरणप्रत्ययः प्लस तिङ् प्रत्ययः इस् इक्वल् टु क्रियापदम् पठ प्लस अ प्लस ति इस् इक्वल् टु पठति आत्मनेपदस्य उदाहरणं पश्यामश्चेत् वन्द प्लस अ प्लस ते इस् इक्वल् टु वन्दते अत्र प्रथमगणस्य विषये कश्चित् महत्त्वपूर्णः विषयः ज्ञातव्यः प्रथमगणस्य विकरणप्रत्ययः अकारः विशेषः अकारः अस्ति सामान्य अकारः नास्ति विशेषः अकारः अस्ति इति अहं किमर्थम् उक्तवान् पश्यतु ध्यानं दत्वा पश्यतु प्रथमगणस्य विकरणप्रत्ययः अकारः धातौ गुणादेशं कारयति पुनरेकवारं वदामि प्रथमगणस्य विकरणप्रत्ययः अकारः धातौ गुणादेशं कारयति किं नाम गुणादेशः कः अर्थः गुणादेशस्य यदि धातु मध्ये इकारः अस्ति ह्रस्व भवतु वा दीर्घः भवतु तस्य इकारस्य यदि एकारः भवति
तत्परिवर्तनं गुणादेशः इति नाम्ना ज्ञायते। तथैव उकारस्य ओकारः यदि भवति तत्परिवर्तनं गुणादेशः इति नाम्ना ज्ञायते। ऋकारस्य अर् भवति तत्परिवर्तनम् अपि गुणादेश इति नाम्ना ज्ञायते। परन्तु गुणादेश इत्युक्ते गुणसन्धि इति न, गुणसन्धि सम्पूर्णरूपेण भिन्ना अस्ति। तत्र द्वयोः वर्णयोः मेलनेन तृतीयवर्णस्य निर्माणं भवति। यथा नील प्लस ईश अकार इकारयोः मेलनेन एकारः भवति, सः गुणसन्धि अस्ति। परन्तु अत्र गुणादेशः अस्ति इत्युक्ते केवलम् इकारस्य एकारः, उकारस्य ओकारः, ऋकारस्य अर् भवति, तस्य नाम गुणादेशः। उदाहरणं पश्यामः। जी धातु अस्ति प्रथमगणस्य, जी प्लस प्रथमगणस्य विकरणप्रत्ययः अ प्लस ति। इदानीम् इकारस्य एकारः भवति गुणादेशः, अतः जे प्लस अ प्लस ति। अनन्तरम् अयादिसन्धि भवति जयति, अनेन प्रकारेण जयति इति रूपं सिद्ध्यति। भूधातोः उदाहरणं पश्यामश्चेत् भू प्लस अ प्लस ति, उकारस्य गुणादेशः ओकारः, अथ भो प्लस अ प्लस ति। ओ प्लस अ अयादिसन्धि भवति भवति। ऋकारस्य उदाहरणं पश्यामश्चेत् तृ प्लस अ प्लस ति, ऋकारस्य अर् भवति तर् प्लस अ प्लस ति तरति। अनेन प्रकारेण प्रथमगणस्य विकरणप्रत्ययः अकारः गुणादेशं कारयति। इदानीं पश्यतु एषः गुणादेशः कुत्र कुत्र भवति। सर्वप्रथमं तु धातोः अन्तिमवर्णः यदि इकारः उकारः ऋकारः, ह्रस्व भवतु वा दीर्घः भवतु, परन्तु इकारः उकारः ऋकारः अस्ति चेत् गुणादेशः भवति। उदाहरणं किम्? जी जयति, नी नयति, भू भवति, तृ तरति। अतः धातोः अन्तिमवर्णः ह्रस्व नो चेत् दीर्घः, इकारः उकारः ऋकारः अस्ति चेत् धातौ गुणादेशः भवति। अन्यस्मिन् अपि एकस्मिन् स्थले गुणादेशः भवति। धातौ उपधावर्ण, उपधा इत्युक्ते सेकेण्ड् लास्ट् पेनल्टिमेट्, धातोः उपधावर्णः यदि ह्रस्व इकारः ह्रस्व उकारः नो चेत् ह्रस्व ऋकारः अस्ति तदा अपि गुणादेशः भवति। उदाहरणं पश्यामः। तिप् इति प्रथमगणस्य धातुः अस्ति। तिप् इत्युक्ते टु फ्लो, टु ऊज् औट्, टु कम् औट् फ्रोम् अ पोर्, इट् इस् कॉल्ड् तिप्। तस्य इकारः अन्तिमवर्णः नास्ति, जी धातोवत् अन्तिमवर्णः नास्ति इकारः, परन्तु उपधावर्णः अस्ति, ह्रस्व इकारः अस्ति, तस्यापि गुणः भवति। इकारस्य गुणः एकारः, तिप् धातोः तेपते इति रूपं भवति। कृष क्रोशति, तत्रापि ऊकारस्य ओकारः, कृष कर्षति, ऋकारस्य अर् भवति। परन्तु अत्र स्मर्तव्यम्, एषः उपधावर्णः ह्रस्वः एव भवेत्। यदि एषः उपधावर्णः दीर्घः अस्ति तर्हि एतादृशः गुणादेशः न भवति। यथा क्रीड, तत्र उपधावर्णः दीर्घः अस्ति अतः क्रीडति, तत्र क्रीडति इति न भवति, क्रीडति इत्येव भवति। कूज कूजति, अत्र उपधावर्णः दीर्घः अस्ति अतः गुणादेशः न भवति। अतः प्रथमगणस्य विषये किं किं ज्ञातव्यम्? प्रथमगणस्य गणविकरणप्रत्ययः अकारः, एषः अकारः धातौ गुणादेशं कारयति। एषः गुणादेशः कुत्र कुत्र भवति? धातोः अन्तिमवर्णः यदि ह्रस्व नो चेत् दीर्घ इ ऊरु अस्ति तर्हि गुणादेशः भवति, अथवा धातोः उपधावर्णः इत्युक्ते सेकेण्ड् लास्ट् वर्णः यदि इ ऊरु ह्रस्वः एव इकारः उकारः ऋकारः अस्ति
तर्हि गुणादेशः भवति. एतत् सम्पूर्णरूपेण अवगतं? संशयः सन्ति? अवगतम्. हा, अस्तु, तर्हि अग्रे गच्छामः. प्रथमगणस्य विषये यद्यद् अस्माभिः इदानीं पठितमस्ति तत् प्रायः पर्याप्तमस्ति. प्रथमगणस्य विषये इतोपि विषयाः सन्ति, परन्तु अस्माभिः सर्वे गणाः अपि पठनीयाः, अतः प्रथमगणम् अत्रैव विरम्य अग्रे गच्छामः. अनन्तरं पश्यामः षष्ठः गणः, सिक्स्थ् गण. षष्ठगणस्य नाम अस्ति तुदादिगणः. किमर्थं तुदादिगणः? तस्य गणस्य प्रथमः धातुः अस्ति तुद्, तुद्व्यथने. तुद्धातु प्रथमः धातुः अस्य गणस्य, अतः अस्य गणस्य नाम तुदादिगणः. अस्य गणस्य अपि विकरणप्रत्ययः अकारः एव अस्ति. प्रथमगणस्य विकरणप्रत्ययः अपि अकारः अस्ति, षष्ठगणस्य विकरणप्रत्ययः अपि अकारः अस्ति. अतः तत्र सामान्यरूपेण प्रश्नः आगच्छति, द्वौ गणौ किमर्थं कृतौ? सर्वे धातवः प्रथमगणे एव स्थापयन्तु. किमर्थं स्थापयन्तु? तस्य विकरणप्रत्ययः अपि अकारः अस्ति. परन्तु तत्र सूक्ष्मः भेदः अस्ति. कः सः भेदः? षष्ठगणस्य विकरणप्रत्ययः अकारः धातौ गुणादेशं न कारयति. पश्यन्तु, प्रथमगणस्य विकरणप्रत्ययः धातौ गुणादेशं कारयति, षष्ठगणस्य विकरणप्रत्ययः धातौ गुणादेशं न कारयति. उदाहरणं पश्यामः चेत् स्पष्टं भवेत्. लिख् इति षष्ठगणस्य धातुः अस्ति. अत्रापि उपान्त्यस्थने स्थाने ह्रस्व इकारः अस्ति, परन्तु षष्ठमगणस्य धातुः अस्ति, अतः षष्ठमगणस्य विकरणप्रत्ययः आगच्छति. सः अकारः गुणादेशं न कारयति, अतः लिख् प्लस् अ प्लस् ति लिखति इति रूपं भवति. यदि एषा धातुः प्रथमगणस्य अभविष्यत् तर्हि किम् अभविष्यत्? उपान्त्य इकारस्य एकारः भूत्वा लेखति इति रूपसिद्धिर् अभविष्यत्. परन्तु तथा न भवति. लिख प्लस् अ प्लस् ति लिखति इति भवति. किमर्थम्? एषा धातुः षष्ठगणस्य धातुः अस्ति. अतः अन्यद् उदाहरणं पश्यामः. तुद् प्लस् अ प्लस् ति तुद् ति. तुद् इत्युक्ते टु ट्रबल्, टु इरिटेट् सम्बडि. तुद् प्लस् अ प्लस् ति तुदति. तत्रापि उकारस्य ओकारः न भवति. तुदति इत्युक्ते तुदति एव तिष्ठति. किमर्थं तिष्ठति? षष्ठमगणस्य विकरणप्रत्ययः धातौ गुणादेशं न कारयति. क्षिप प्लस् अ प्लस् ति क्षिपति. अत्रापि इकारस्य उकारः न भवति. अतः षष्ठगणस्य धातु विकरणप्रत्ययः अपि अकारः अस्ति, परन्तु एषः अकारः गुणादेशं न कारयति. षष्ठमगणस्य अन्यापि केचन विशेषाः सन्ति, एतदपि ज्ञातव्यम्, परन्तु तेषां विषये अत्र न पश्यामः. किमर्थं न पश्यामः? प्रमुखः यः भेदः अस्ति गुणादेशस्य विषये तदस्माभिः सम्यक् दृष्टः अस्ति, अतः अग्रे गच्छामः. इतोपि इच्छन्ति चेत् अनन्तरम् ईमेल रूपेण अहं स्पष्टीकरिष्यामि, परन्तु अत्र अस्मिन् वर्गे एषः एकः प्रमुखः भेदः सम्यक् रूपेण ज्ञायते चेत् पर्याप्तम्. कः भेदः? षष्ठगणस्य विकरणप्रत्ययः अकारः गुणादेशं न कारयति, प्रथमगणस्य विकरणप्रत्ययः अकारः गुणादेशं कारयति. अग्रे गच्छामः, चतुर्थगणस्य विषये पश्यामः. चतुर्थ दशमगणस्य विषये प्रथमं पश्यामः. अस्तु, चिन्ता मास्तु. हलो, दश. हा, वदतु, प्रश्नः अस्ति वा? वदतु. हौ डु वि डिटर्मैन् दट् गिवन् लि आर् भू, लिक् आर् भू, हौ टु डिटर्मैन् वेदर् इट्स् फस्ट् गण आर् सिक्स्थ् गण? हौ डु वि डिटर्मैन्? सो यु हव् टु सी द रूप. इफ् देर् इस् अ गुण, इट् इस् prathamagana. If there is no guna, it is a shashthamagana. But in general, the rules that I am telling are not used for determining, are basically used for identifying. So looking at the rupa, you should be able to identify and you should be able to derive other rupas.
You get what I'm saying? Yeah, but... So there will be a book of dhatus which contains all 2000 dhatus, and for each dhatu it will say which gana it belongs to. Okay, so there is, so this rule is not in general a rule for determining. It can be used. For example, if you just look at likha, tatra gunaha na bhavati yatah samanrupena jnatum shakyate shashtha ganasya eva asti prathama ganasya bhava bhavati cha kim bhavati lekhati iti rupam bhavati kila. Yes. It is not happening like that. Therefore, yes. It is fixed gana. So there are some heuristics like this that can be used to determine the gana of that. Yeah. My question is, for example, I don't know likati is the word. Okay. Now I have dhatu lik, and I know vikarana pratyaya as a, and I combine it ting pratyaya. So by seeing, because I know first gana, I might make it as lekati and presume it to be right one. Yeah. So the point so is, either you should know which gana it belongs to, or you should know the form, the rupam likati form. One of this right. This is not a logic of like randomly giving a word. I mean, if you even don't know if it is a dhatu properly, it doesn't make sense to just apply the equation and create the form. Right? Okay. So it is primarily to understand what how a form is derived and to understand why this particular form exists in that way. Okay. Got it? Thanks. So unless you know, if you just know it is, if it just randomly dhatu given to you, you will have to look a book to find out which gana it belongs to. There is no magical rule. Just by looking at the dhatu, you can find out. Okay. Understood. Okay. Yeah. Thanks. Astu. Anya api prashna asti chet vadatu. Tarhi idanim. दशमगणस्य विषये पश्यामः दशमगणस्य नाम चुरादिगणः किमर्थं प्रथमः धातुः चुरस्तेये टु स्टील इति प्रथमः धातुः अस्य गणस्य विकरणप्रत्ययः अस्ति अय उदाहरणं पश्यामः कथ प्लस अय प्लस ति कथयति अत्र पश्यतु अय इति संपूर्णम् अस्ति य इज नॉट हाफ य इज फुल इट इज कथ प्लस अय प्लस ति कथयति अत्र कः विशेषः दशमगणस्य अय प्रत्ययः अपि धातौ गुणादेशं कारयति सो इट इज काइंड ऑफ सिमिलर टू फर्स्ट गणा बिकॉज़ इट विल डू अ गुणादेश इन द धातु लेट्स सी द एग्जांपल तत्पूर्वं गुणादेश इत्युक्ते अन्तिमवर्णः इकार इकारस्य एकारः उकारस्य ओकारः ऋकारस्य अर् उपधायामपि ह्रस्ववर्णस्य इकारस्य एकारः उकारस्य ओकारः ऋकारस्य अर् इति गुणादेशः नाम्ना ज्ञायते विद् इति धातुः अस्ति चेत् विद् प्लस् अय् प्लस् ते गुणादेशः वेद प्लस अय प्लस ते वेदयते चुर इति अन्यद् उदाहरणं पश्यामः चुर प्लस अय प्लस ति उकारस्य ओकारः चोर प्लस अय प्लस ति चोरयति एतादृशं दशमगणस्य विकरणप्रत्ययः अपि धातौ गुणादेशं कारयति अतः वयं किं दृष्टवन्तः प्रथमगणस्य अकारः गुणादेशं कारयति षष्ठगणस्य अकारः गुणादेशं न कारयति दशमगणस्य अय प्रत्ययः गुणादेशं कारयति चुर चोरयति विद वेदयते अग्रे गच्छामः चतुर्थगणस्य विषये पश्यामः चतुर्थगणस्य नाम अस्ति दिवादिगणः किमर्थं प्रथमः धातुः अस्ति दिव् अतः दिवादिगणः तस्य विकरणप्रत्ययः अस्ति यकारः गुणादेशस्य विषये वदामश्चेत् चतुर्थगणस्य विकरणप्रत्ययः यकारः गुणादेशं न कारयति नृत् प्लस् य प्लस् ति नृत्यति ऋकारस्य अर् इति न भवति नृत्यति युध् प्लस् य प्लस् ते युध्यते क्षिप प्लस य प्लस ति
क्षिप्यति खिद प्लस य प्लस ते खिद्यते अतः नृत्यति युध्यते एतानि सर्वाणि मन्यति एतानि मन्यते एतानि सर्वाणि रूपाणि यानि वयं पश्यामः तानि सर्वाणि चतुर्थगणस्य रूपाणि सन्ति तत्र य इति विकरणप्रत्ययः अस्ति सः विकरणप्रत्ययः गुणादेशं न कारयति अतः वयं किं दृष्टवन्तः 1, 4, 6, 10 प्रथमा चतुर्था षष्ठा दशमः चत्वारः गणाः वयं दृष्टवन्तः गणाः अस्माभिः दृष्टाः तत्र प्रथमगणस्य विकरणप्रत्ययः गुणादेशं कारयति दशमगणस्य विकरणप्रत्ययः गुणादेशं कारयति चतुर्थषष्ठगणयोः विकरणप्रत्ययौ गुणादेशं न कारयतः अतः संक्षेपरूपेण पश्यामः चेत् पश्यन्तु ऐ गिव् यू 1 मिनिट् टु लुक् एट् द टेबल् ध्वादिगणः दिवादिगणः तुदादिगणः चुरादिगणः अप्राक्सिमेट् धातुसङ्ख्या अपि तत्र दत्ता अस्ति स्मरन्तु 2000 धातुस् आहत्य 2000 धातवः तेषु 1000 धातवः भ्वादिगणे सन्ति 50-100 धातवः तुदादिगणे तथा दिवादिगणे 500 धातवः चुरादिगणे प्रत्येकस्य विकरणप्रत्ययः मया दत्तः अस्ति तत्र गुणादेशः भवति वा न भवति तदपि दत्तमस्ति उदाहरणमपि दत्तमस्ति अहम् एकं निमिषं ददामि सम्यक् रूपेण चार्ट् पश्यतु अतः पश्यतु किमस्ति आउट ऑफ 2000 धातुस् 2000 धातुभ्यः 1800 धातवः 90% धातवः एतेषु चतुर्षु गणेषु सन्ति 1000 प्लस 150 प्लस 150 प्लस 500 इज इक्वल टू अप्रोक्सिमेटली 1800 सो इवन इफ यू मेमोराइज दीज फोर गणा एंड दीज आर वेरी इजी इवन इफ यू अंडरस्टैंड दीज फोर गणास थरली वेल you will be able to score 90% in the exam. 90% of the dhatus are from these four ganas. That is the reason why we take these four ganas in the beginning. Anye shat ye ganaha santi, teshu sarveshu ahatya 10% dhatavaha santi. Tesham api adhyanam kurmaha, parantu sarva prathamam etesham sarvesham gananam samyak adhyanam kurvantu iti prarthaye. संशया सन्ति चेत् पृच्छन्तु नो चेत् अग्रे गच्छामः अस्तु अग्रे गच्छामः प्रश्नः अस्ति वा भगिनी अग्रे गच्छामः गच्छतु आम् अस्तु तर्हि नवमगणस्य विषये पश्यामः नाउ थिङ्ग्स् आर् गोयिङ्ग् टु बिकम् लिटिल् बिट् मोर् इण्ट्रेस्टिङ्ग् एण्ड् मोर् काम्प्लेक्स् नवमगणस्य त्रय गणविकरणाः सन्ति सो गोयिङ्ग् अहेड् ईच् गणा विल् हेव् मोर् देन् वन् गणविकरण एण्ड् देर् विल् बि फिक्स्ड् रूल्स् रिगार्डिङ्ग् विच् आफ् देम् विल् बि अप्लैड् वेर् सो ऐ ट्रै टु बि ब्रीफ्लि एक्स्प्लेन् ऐ ट्रै टु ब्रीफ्लि एक्स्प्लेन् एस् मच् एस् पासिबल् यत्र यत्र किञ्चित् क्लिष्टमस्ति तत्र तत्र त्यक्त्वा अग्रे गच्छामः किमर्थम् अद्य केवलम् ओवर्व्यू सारांशरूपेण सर्वे गणाः अस्माभिः दृश्यन्ते अतः नवमगणस्य क्र्यादिगण इति तस्य नाम तस्य विकरणप्रत्ययः अस्ति ना द बेसिक् विकरणप्रत्यय इस् ना केषुचन स्थलेषु ना विकरणस्य नी इति आदेशः भवति केषुचन अन्यस्थलेषु न इति आदेशः भवति सो ओरिजिनल् विकरण इस् ना समटैम्स् इट् गेट्स् कन्वर्टेड् टु नी एण्ड् सम् अदर् टैम्स् इट् गेट्स् कन्वर्टेड् टु न लेट्स् सी एन् एक्साम्पल् The typical example for Navagana is the dhatu ki to purchase. Kreenati, kreenitaha, kreenanti. Pashyatu keshu chanasthaleshu na asti, keshu chanasthaleshu ni asti, keshu chanasthaleshu na asti. Kreenati, kreenitaha, kreenanti. Kreenasi, kreenitaha, kreenitha, kreenami. क्रीणीवः क्रीणीमः तत्र न किमर्थम् आगतवान् क्री मध्ये रकारः अस्ति रेफः अस्ति
अतः नकारस्य णकारः भवति मूलरूपेण विकरणप्रत्ययः तु नकारः एव अस्ति सो इफ इन अ धातु यू सी ना और नी और न इट इज अ स्ट्रांग सिग्नल दैट इट दिस धातु विल बिहेव एग्जैक्टली लाइक क्री धातु सो इफ यू मेमोराइज द टेबल फॉर क्री धातु विच इज प्रेटी इजी आई हैव जस्ट गिवन इट ऑन द स्क्रीन You should be able to pick up any random dhatu of Navama Gana and you should be able to create all its forms exactly identical to this table. Udharani Pashyamaha, Push plus Na plus Ti. Push ityukte to nourish, to nurture. Push plus Na plus Ti, Pushnati. Idanim Rupani Katham Bhavanti? Pushnati, Pushnitaha, Pushnanti. Just like krinati, krinitaha, krinanti, you will have pushnati, pushnitaha, pushnanti. Bhagavad Gita yam asti kila? Pushnami chaushadhi sarva somo bhutva rasatmaka panchadashadhyayaha. Pushnami, just like krinami, you have pushnami. Kri dhatoho rupani samyak jani masche navagamaganasya sarvesham dhatunam adhyanam sulabham bhavati. Jnyadhatu जानाति जानाति जानीतः जानन्ति अनेन प्रकारेण रूपाणि भवन्ति अश्र धातु अश्र प्लस ना प्लस ति अश्नाति खादति इति अर्थः गृह प्लस ना प्लस ति गृह्णाति स्वीकरोति प्राप्नोति इति अर्थः व्रू प्लस नी प्लस ते वृणीते पश्यतु आत्मने पदम अस्ति चेत् नी आगच्छति परस्मै पदम अस्ति चेत् प्रथमं ना आगच्छति परंतु दोस डिफरेंसेस आर स्लाइटली कॉम्प्लेक्स वी विल नॉट टॉक अबाउट देम राइट नाउ व्रू प्लस नी प्लस ते वृणीते वृणीते वृणाते वृणते इतानि अनेन प्रकारेण रूपाणि भवन्ति मी प्लस नी प्लस ते मिनीते मिनीते इत्युक्ते टु डिस्ट्रॉय और टु चेंज टु ऑल्टर मिनीते अनेन प्रकारेण क्रियादिगणस्य धातूनां रूपाणि भवन्ति सो माय रिक्वेस्ट इज प्लीज मेमोराइज दिस 9x3 मैट्रिक्स फॉर क्री धातु एंड जस्ट अप्लाई इट इन द सेम वे फॉर गृह ज्ञा अश पुष एंड सो ऑन सिमिलरली Go and find out one such set for Atmanepadam and you can use it for other Atmanepadi dhatus. Tatra dvitiya stambe prathama panktau dhatu gruha dattam asti parantu moolataha graha dhatu asti. Graha asti parantu tasya haan gruha iti bhavati. Moola dhatu tu graha asti parantu tasya prathamam gruha iti parivartanam bhavati tatpashat na vikarana pratya agachati. So for all practical purposes, you can say Gruha is a Dhatu. Yatha, then there are a lot of such examples like Mool Dhatu is Gama, but it will get converted to Gachha and then you will have Gachati, Gachata, Gachanti. So in the same way, the Gruha Dhatu will get converted to Gruha and then you will have Gruha plus Na plus the Grindhati. Anyaha Prashna Astiva? अग्रे गच्छामः इदानीं पञ्चमगणस्य विषये पश्यामः पञ्चमगणस्य नाम अस्ति स्वादिगणः स्वादिगणस्य विकरणप्रत्ययः अस्ति नू सो द ओरिजिनल विकरणप्रत्ययः इज नू समटाइम्स इट विल गेट कन्वर्टेड टू नो सो मूलप्रत्ययः नू अस्ति केषुचन स्थलेषु तस्य नो इति भवति उदाहरणं पश्यामश्चेत् प्रायः स्पष्टं भवेत् आप इति धातु आप्नोति आपनूतः आपनुवन्ति आपनोषि आपनूतः आपनुथ आपनोमि आपनुवः आपनुमः अतः पश्यतु आप प्लस नो प्लस ति इज इक्वल टू आपनोति वयं सर्वे जानीमः शृणोति तथैव अनेन प्रकारेणैव भवति एकस्य धातोः रूपाणि सम्यक् रूपेण जानीमः चेत् अन्येषां सर्वेषां धातूनामपि रूपाणि तादृशानि एव भवन्ति अतः उदाहरणानि पश्यामः चेत् शक् प्लस नो प्लस ति शक्नोति शक्नोति
शक्नुतः शक्नुवन्ति अनेन प्रकारेण रूपाणि भवन्ति सु प्लस नो प्लस ति सुनोति सुनोति इत्युक्ते टु एक्स्ट्राक्ट् फ्रम् टु टेक् द इसेन्स् औट् टु एक्स्ट्राक्ट् सुनोति आत्मनेपदस्य उदाहरणानि पश्यामः अश् प्लस् नु प्लस् ते अश्नुते अश्नुते इत्युक्ते टु एण्टर् टु फिल् संथिङ्ग् वित् अश्नुते चिनुते चि प्लस् नु प्लस् ते चिनुते टु गेदर् सि प्लस् नु प्लस् ते सिनुते सिनुते इत्युक्ते टु बैण्ड् सो चिनुते सिनुते अश्नुते चिनुते चिन्वाते चिन्वते सिनुते सिन्वाते सिन्वते एतानि अनेन प्रकारेण रूपाणि भवन्ति सो जस्ट् रिमेम्बर् वन् चार्ट् फार् परस्मैपद वन् चार्ट् फार् आत्मनेपद एण्ड् आल् दीस् काम्प्लेक्स् धातुस् इन् आल् युर् बिगिनर् क्लासेस् युर् टीचर्स् मस्ट् हेव् टोल्ड् यू दीस् आर् स्पेशल् केसेस् लैक् क्रु धातु इस् अ स्पेशल् केस् आप धातु इस् अ स्पेशल् केस् सो देर् इस् नथिङ्ग् काल्ड् स्पेशल् इन् संस्कृत् If you just understand these 10 ganas, all that you have to do is when you pick a dhatu, you should know from the dhatu part which gana it belongs to, and then automatically all its forms will follow. Of course, there are going to be some minor exceptions and sub-rules and all that, but that we can talk about later on. This logic will help you to deduce 99% of the forms without thinking about any particular special case. अनेन प्रकारेण पञ्चमगणस्य विकरणप्रत्ययः नु अस्ति अनेन प्रकारेण तस्य रूपाणि भवन्ति अग्रे पश्यामः अष्टमगणः अष्टमगणस्य धातु प्रथमः धातुः तन् तनुविस्तारे टु एक्स्पाण्ड् अतः अस्य धातुः नाम तनादिगणः अस्य विकरणप्रत्ययः उ समटैम्स् इट् गेट्स् कन्वर्टेड् टु ओ उदाहरणं पश्यामः तनधातुं स्वीकृत्य एव उदाहरणं पश्यामः तनोति तनुतः तन्वन्ति तनोषि तनुतः तनुथ तनोमि तनुमः तनुमः सो समटैम्स् देर् इस् एन् ओ समटैम्स् देर् इस् एन् उ नौ देर् इस् वन् वेरि इम्पार्टेण्ट् थिङ्ग् टु रिमेम्बर् ओवर् हियर् अत्र विकरणप्रत्ययः नो इति नास्ति पश्यतु धातु मध्ये किं दृश्यते तनोति परन्तु तत्र विकरणप्रत्ययः नो इति नास्ति विकरणप्रत्ययः उ अथवा ओ अस्ति धातोः नकारः तत्र आगच्छति मूलरूपेण धातुः अस्ति तन् सो देट् नकार इस् इन् द धातु नाट् इन् द विकरण इफ् यु कम्पेर् इट् वित् कम्पेर् इट् वित् से सुनुते आर् आप्नोति इन् दोस् केसेस् द नकार इस् वित् द विकरणप्रत्ययः In the current case, the nakara is with the dhatu. So with some other examples, praya spashtam bhavati. Kru plus o plus ti karoti. Man plus u plus te manute. Manute is to believe, to understand. Manute. Anena prakarena ashtamaganasya rupani siddhyanti. Etavati avat prashna santi va? No, great. अग्रे गच्छामः तर्हि द्वितीयगणं पश्यामः द्वितीयं गणं द्वितीयगणस्य नाम अदादिगणः वेरि ईजि विकरणप्रत्ययः नास्ति एव किमपि नास्ति अस् प्लस् ति इस् इक्वल् टु अस्ति ब्रू प्लस् ते इस् इक्वल् टु ब्रूते या प्लस् ति इस् इक्वल् टु याति वेरि सिम्पल् याति यातः यान्ति यासि याथः याथ Yami, Yavaha, Yama. Very simple forms. Shas plus ti is equal to shasti. Sna to take bath. Sna plus ti is equal to snati. Han plus ti is equal to hanti. Ad plus ti is equal to atti. As to sit down. As plus te is equal to aste. So dvitiya gana is very easy. Dvitiya gana se vikarana pratyaha eva nasti. Ataha sulabha prakarena tasya rupani bhavanti. Kevalam dhatuna sahatim pratyasa yojanam krutva rupa siddhihi bhavati. Agre gachamaha tritiya gana se vishaya pashamaha. Now the complexity is increasing.
तृतीयगणस्य नाम अस्ति जुहोत्यादिगणः तृतीयगणस्य अपि विकरणप्रत्ययः नास्ति द्वितीयगणस्य यथा विकरणप्रत्ययः नास्ति तथा तृतीयगणस्य अपि विकरणप्रत्ययः नास्ति परन्तु तृतीयगणस्य विषये अन्यः अपि एकः विशेषः अस्ति तृतीयगणे धातोः द्वित्वं भवति द्वित्व इत्युक्ते रिपिटिशन् उदाहरणं पश्यामश्चेत् स्पष्टं भवेत् दा दादाणि टु गिव् दा धातु तृतीयगणस्य धातुः अस्ति दा प्लस् ति पश्यतु विकरणप्रत्ययः नास्ति अतः यु जस्ट् टेक् द धातु तत्पश्चात् तिङ् प्रत्ययः आगच्छति दा प्लस् ति अस्याम् अवस्थायां द्वित्वं भवति द्वित्वम् इत्युक्ते रिपिटिशन् दा प्लस् ति पश्यतु धातोः रिपिटिशन् भवति दा प्लस् ति अनन्तरं किञ्चित् अन्यत् परिवर्तनं भवति कीदृशं परिवर्तनं भवति इदानीं न पश्यामः परन्तु सामान्यं परिवर्तनं भवति दा प्रथमः दा अस्ति तस्य आकारस्य ह्रस्वः भवति अतः द प्लस् दा प्लस् ति ददाति सो वेर् एवर् यु सी अ धातु बीङ्ग् रिपीटेड् इट् सेल्फ् इन् अ फार्म् इट् इस् टिपिकलि अ तृतीयगण उदाहरणानि पश्यामः भी बिभेति भी धातु रिपीट्स् एण्ड् देन् अ मैनर् ट्रान्स्फर् अन्यपरिवर्तनं भवति मैनर् ट्रान्स्फर्मेशन् हेपन्स् भी प्लस् ति बिभेति हू प्लस् ति जुहोति धा प्लस् ति दधाति हा प्लस् ति जहाति मी इत्युक्ते टु मेजर् मी प्लस् ते मिमीते अनेन प्रकारेण द्वित्वं भवति तत्पश्चात् किञ्चित् लघुपरिवर्तनं भवति तत्पश्चात् रूपनिर्मितिः भवति प्रश्नः अस्ति वा नो चेत् अग्रे गच्छामः अन्तिमः गणः अस्ति सप्तमः गणः हा वदतु तत् कथं जानीमः प्रीवियस् स्लैड् गच्छतु हा एकनिमिषम् हा वदतु एतत् कथं जानीमः I'm sorry, पुनरेकवारं वदतु धातुः हा तत्र विशेष अन्यत् देर् आर् लैक् थ्री आर् फोर् रूल्स् वेरि वेरि क्लियर् रूल्स् आर् देर् सो इफ् यु वाण्ट् ऐ विल् टेल् यु बट् प्राबब्लि देट् विल् मैट् बि औट् आफ् स्कोप् आफ् युर् सिलेबस् बट् फार् एक्साम्पल् वाट् हेपन्स् इस् इफ् द धातु द लेटर् देट् इस् गेटिङ्ग् रिपीटेड् is the fourth letter of that line like pa pha ba bha ma or ka kha ga gha nga then the repeated letter gets converted to the third letter you get what I'm saying so there are fixed rules about that so for example you have bhi ka varga asti chet bhinnam ka varga shamyatam kim tritiya stambha agachhati ha yadi chaturtha stambha asti chet tritiya stambha agachhati यदि हकारः अस्ति चेत् जकारः आगच्छति सो देर् आर् टु पर्टिक्युलर् रूल्स् एक्चुलि देर् आर् थ्री रूल्स् ऐ टेल् यू आल् थ्री फस्ट् द रिपिटिशन् हेपन्स् इस् देट् क्लियर् अस्तु अनन्तरं देर् आर् थ्री थिङ्ग्स् देट् हेपन् द फस्ट् थिङ्ग् इस् देट् द फस्ट् धातु इन् द रिपिटिशन् बिकम्स् ह्रस्व एण्ड् द सेकेण्ड् धातु इफ् इट् इस् आल्रेडि ह्रस्व इट् गेट्स् अ गुणादेश So see what happens, not raswa, it gets a gunadesh. So see what happens, B is there, you have B plus B. I can show you on a different slide. You can see an empty screen now? Not yet. Okay, just hold on, I'll explain. Just one second. Can you see an empty screen? Astu. Tarhi kim bhavati? फस्ट् इस् द द्वित्वं भवति द्वित्वं भवति द्वितीयं प्रथमः धातुः ह्रस्वः भवति
वर्ग द्वितीयः च भवति द्वितीयः धातुः गुणादेश द्वितीयः धातुः गुणादे द्वितीये धातौ गुणादेशः भवति ओके सो भी इति उदाहरणमस्ति भी प्लस पी यू डू अ रिपीटेशन सो भी प्लस पी सो दैट्स रूल नंबर वन द्वित्वं भवति रूल नंबर टू सेज प्रथमः धातुः ह्रस्वः भवति सो इंस्टेड ऑफ दिस दीर्घ भी यू आर गोइंग टू क्रिएट ह्रस्व भी एंड वर्ग तृतीयः भवति इत्युक्ते प फ ब सो यू आर गोइंग टू से बी द थर्ड रूल सेज द्वितीय धातु गुणादेशः भवति सो व्हाट इज अ गुणादेश इकारस्य एकारः सो भी विल बिकम अ भे सो बी भेति सो इट इज लाइक दिस दैट द फॉर्म ऑफ भी धातु इज क्रिएटेड नाउ लेट्स सी हाउ इज ददाति फॉर्म्ड यू हैव दा प्लस ती दा धातु प्लस ती इन द फर्स्ट स्टेप देयर विल बी द्वित्व सो दा प्लस ती इन द सेकंड स्टेप द प्रथम धातु बिकम्स ह्रस्व इट इज ऑलरेडी अ वर्ग तृतीय सो देयर इज नो ट्रांसफॉर्मेशन एंड द्वितीय धातु दा यू कैनॉट हैव अ गुणादेश देयर बिकॉज गुणादेश इज ओनली फॉर ई टू ए ऊ टू ओ एंड रू टू अर देयर इज नो गुणादेश गिवन फॉर आ सो दा रिमेन्स एज इट इज सो ददाति गॉट इट इज दिस क्लियर व्हाट आई वाज टॉकिंग यस बट जुहोति राइट नाउ रिगार्डिंग जुहोति द ओनली फोर्थ रूल दैट आई डिड नॉट मेंशन हियर is a very special case of h so prathamah hakarah jakarah bhavati as the very special case of h prathamah hakarah jakarah bhavati so we'll have who plus ti so what will happen I'll just erase this who plus ti the original dhatu is who So we have who plus t. Prathamaha dhatuhu rasvaha bhavati. So who will become rasva? Her doesn't come in any varga. So you cannot have a varga tritiya. Dvitiya dhatu gunadesha bhavati. So it will be who t. And finally, prathamaha hakaraha jakaraha bhavati. So ju ho t. So these are the only four rules. In fact, in the second rule, when you say prathamah dhatu rasva bhavati, varga tritiyah bhavati, there is a simplification. Yadi varga chaturthah asti, tada eva varga tritiyah bhavati. If it is varga prathama or varga tritiyah or varga panchama, there is no transformation. So you say varga chaturthah asti, kshamyatam, asti chet varga tritiyah bhavati, no chet na bhavati. So if you say this last example of mimite, you have me plus te. Now me is not varga chaturtha, it is varga panchama, so it does not become varga tritiya. So you just have mimite. There are some minor more rules, but we'll not go in those details. I think whatever I have explained for now is sufficient enough. Is this clear? अग्रे गच्छामः तर्हि सप्तमगणस्य विषये पश्यामः सप्तमगणस्य विकरणप्रत्ययः अस्ति न केषुचन स्थलेषु नकारस्य अकारस्य लोपः भवति सो इट्स् ओन्लि हाफ् न सो द ओरिजिनल् विकरणप्रत्ययः इस् द फुल् न sometimes the akara gets deleted and you end up in half na you can mute karo astu dhanyavada saptamaganasya vishaye kinchit nutanam jnatavyam asti saptamaganasya vikarana pratyayah bahu special visheshah asti kimartham visheshah asti सप्तमगणस्य विकरणप्रत्ययः
धातोः अन्तिमवर्णात् पूर्वम् आगच्छति. उदाहरणं पश्यामः. भिद इति सप्तमगणस्य धातु अस्ति. भिद प्लस न इति सप्तमगणस्य प्रत्ययः प्लस ति इति तिङ् प्रत्ययः. भिद प्लस न प्लस ति अस्याम् अवस्थायां सप्तमगणस्य विकरणप्रत्ययः धातोः अन्तिमवर्णात् पूर्वम् आगच्छति. सो दैट नकार विल नॉट रिमेन इन इट्स प्लेस बट इट विल गो एंड प्लेस इटसेल्फ बिफोर द लास्ट लेटर ऑफ द धातु. सो द लास्ट लेटर ऑफ द धातु इज द. सो नकारः दकारात् पूर्वं गच्छति. भी न द ति इति रूपं भवति. यु कंबाइन यु डू चर्त्व भिनति. दकारस्य तकारः चर्त्वं भिनति. सो सप्तमगणः बहु विशेषः गणः अस्ति. तस्य गणस्य गणविकरणं धातोः अन्ते न आगच्छति, धातोः अन्तिमवर्णात् पूर्वम् आगच्छति. अतः भिनति इति रूपं सिद्ध्यति. सो वैल् डूइङ्ग् द फार्म्स् आफ् सेवेन्थ् गणा यु शुड् रिमेम्बर् यु शुड् नाट् इन्सर्ट् द गणविकरण एट् दि एण्ड्. यु शुड् लोकेट् द लास्ट् लेटर्. यु शुड् किक् इट् औट्. किक् इट् औट् मीन्स् जस्ट् शिफ्ट् इट् एण्ड् यु शुड् इन्सर्ट् द गणविकरणम् इन् बिट्वीन्. अन्यानि उदाहरणानि पश्यामश्चेत् स्पष्टं भवति. रुध प्लस् न प्लस् ति नकार विल् गो बिफोर् धकार. नौ बिकास् देर् इस् अ र नकारस्य णकारः भवति. ऋणधि छिद प्लस् न प्लस् ति छिनति. भुज प्लस् न प्लस् ति भुनक्ति. युज प्लस् न प्लस् ते युङ्क्ते. अनेन प्रकारेण सप्तमगणस्य रूपाणि सिद्ध्यन्ति. प्रश्नाः सन्ति वा? अत्र जकारस्य ककारः अपि भवति खलु? कुत्र? युज् जा एव अस्ति खलु, तत्र ककारः आगच्छति. हा, तत्र अन्यत् परिवर्तनं भवति. ककारः भवति. किमर्थं ककारः भवति? तत्र तकारः अस्ति अतः तकारस्य उपस्थितौ चकारस्य ककारः भवति. यदा ककारः भवति तर्हि नकारस्य ङकारः भवति. सो देर् आर् गोयिङ्ग् टु बि सर्टन् ट्रान्स्फर्मेशन्स् बट् दीस् आर् स्पेसिफिक् टु द धातुस् दट् एण्ड् इन् दट् लेटर्. सो इट्स् स्पेसिफिकलि बिकास् युज धातु इस् आत्मनेपदी. सो विल् हाव् दीस् ट्रान्स्फर्मेशन्स्. सो फार् दीस् स्पेशल् केसेस् विल् हाव् टु रिफर् टु द चार्ट्. But most of the other cases you should be able to just do by one basic example. Astu. Astu. Tarhi dasha dhatu dasha gananam sankshepam pashyamaha. We started with bhwadi gana. Prathamaha gana bhwadi gana. Tasya vikarana pratyaya akaraha. Patha plus a plus ti pathati. Vanda kshamyatam. वन्द प्लस् अ प्लस् ते वन्दते. द्वितीयः गणः अदादिगणः. तस्य विकरणप्रत्ययः नास्ति. अस् प्लस् नथिङ्ग् प्लस् ति अस्ति. ब्रू प्लस् नथिङ्ग् प्लस् ति ते ब्रूते. जुहोत्यादिगणस्य द्वित्वं भवति. दा बिकम्स् ददाति. भी बिकम्स् बिभीते, नो चेत् बिभेति. दिवादिगणस्य विकरणप्रत्ययः य. नृत् प्लस् य प्लस् ति नृत्यति. युध् प्लस् य प्लस् ते युध्यते. स्वादिगणस्य विकरणप्रत्ययः नु, नो चेत् नो. आप प्लस् नो प्लस् ति आप्नोति. शक प्लस् नु प्लस् ते शक्नुते. षष्ठमगणः तुदादिगणः. तस्य विकरणप्रत्ययः अकारः, परन्तु एषः अकारः गुणं न कारयति. अतः लिख प्लस् अ प्लस् ति लिखति. मिल प्लस् अ प्लस् ते मिलते. सप्तमः रुधादिगणः. तस्य विकरणप्रत्ययः नकारः. सः नकारः धातोः अन्तिमवर्णात् पूर्वम् आगच्छति. छिद प्लस् न प्लस् ति छिनत्ति. युज प्लस् न प्लस् ते युङ्क्ते. अष्टमगणः तनादिगणः. उकारः, नो चेत् ओकारः. तन प्लस् ओ प्लस् ति तनोति.
वन प्लस ऊ प्लस ते वनुते नवम गणः क्रियादिगणः ना नी न एते विकरण प्रत्ययाः सन्ति क्री प्लस ना प्लस ती क्रीणाति धू प्लस नी प्लस ते धुनीते कंपते इति अर्थः धुनीते दशम गणः चुरादिगणः अय इति तस्य विकरण प्रत्ययः कथ प्लस अय प्लस ती कथयति गण प्लस अय प्लस ते गणयते एतेषु दशसु गणेषु प्रश्नाः सन्ति वा अत्र अस्तु अग्रे गच्छामः तर्हि एते दशगणाः एकेन श्लोकेन एकया कारिकया सम्यक् स्मरणे स्थापयितुं शक्नुमः भ्वाद्यदादि भ्वादि अदादि कम्बैन् कृत्वा भ्वाद्यदादि ज्योत्यादिः द्वादिस्वादिरेव च तुदादिश्च रुधादिश्च तनादि क्रीचुरादयः सो यु रिपीट् द श्लोक 10 टैम्स् अण्ड् प्रोबब्ली विल् मेमरैज़ इट् भ्वाद्यदादि जुहोत्यादि द्वादिस्वादिरेव च तुदादिश्च रुधादिश्च तनादिक्रीचुरादयः अनेन प्रकारेण दशगणानां सम्यक् स्मरणं भवितुं शक्यते सो दिस् इस् आल् समरी आफ् आल् द 10 गणास् देर् आर् कपल् आफ् इम्पार्टेण्ट् डीटेल्स् दट् ऐ हेव् नाट् टाट् बट् दिस् इस् मोर् देन् इनफ् फार् अ बिगिनर् क्लास् आफ् 10 गणास् and at the end for some kind of revision or self study aham kinchit abhyasam api likhitavan I'll share these slides with Nivedita bhagini after the class so that she can share with you all tatra dasha prashna ekadasha prashna santi nimna likhiteshu gita shlokeshu sthitanam kriya padanam ganam nidarshayat so all these are gita shlokas there is the reference given in the bracket next to it Your job is to look at the dhatu and find out which gana it belongs to. Each shloka can have one or more dhatus in it. So you have to be careful enough to identify all dhatus in that particular line, whatever is written on the screen, and tell what is the gana of each of those dhatus. So, Sidanti mamagatrani mukham cha parishushyati. नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः तत्किं कर्मणि घोरे मां नियोजयसि केशव योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यद् करोषि यदश्नासि यद् जुहोषि ददासि तत् सी देयर आर फोर धातुस इन दिस लाइन यद् करोषि यदश्नासि यद् जुहोषि ददासि यत् विशन्ति नाशाय समुद्धवेगा समृद्धवेगाः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः एंड द लास्ट वन व्हिच आई ऑलरेडी टॉट पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः सो यू डोंट हैव टू सबमिट दिस होमवर्क टू एनीबॉडी But do it for your own sake so that you will be able to understand how looking at a dhatu you can easily identify which gana it belongs to and how the forms of these dhatu are created. So atra vayam sthagayamaha prashnaha santi chet pruchhantu no chet shanti mantram pathitva samapayamaha. If you think of any questions later on, feel free to write to me and I'll write as detailed answer as I know. Astu tarhi, samapaya mahava. Astu, dhanyavada mahavadi. Astu, dhanyavada. Ekam shloka dvayam uktva samapaya maha. Adhyanatimira andhasya jnananjana shalakaya chakshurun militam yena tasmai paninaye namaha. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः सो श्वः अस्मिन्नेव समये लकाराणां विषये वयं चर्चां कुर्मः दशलकाराः कीदृशाः सन्ति तेषां प्रत्ययाः के के रूपाणि कानि भवन्ति एतत् सर्वं पश्यामः
अस्तु महोदय अस्तु धन्यवादः धन्यवादः धन्यवादः.